दा यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अधर्मस्य तदात्मानम् सृजाम्यहम् परित्राणाय साधूना विनाशाय च दुष्कृताम् धर्मसंस्थापनाथाय सम्भवा वसुदेवसुतं देवं कौसचाडुप्रमर्दनं देवकी परमानन्दं कृष्णौ वन्दे जगद्गुरुं कृष्णौ वन्दे जगद्गुरुम् ॐ श्रीपरमात्मने नमः श्रीमद्भगवद्गीता अथैकादशोऽध्यायः अर्जुन उवाच मदनुग्रहाय परमं गुह्यमध्यात्मसञ्जितं यत्तो योक्तं वचस्तेन मोहयं विगतो मम भवाप्ययो हि भूतानां श्रुतौ विस्तरशो मया त्वत्तः कमलपत्राक्षमाहात्म्यमपि चा व्ययम् एवमेतद्यथाथ परमेश्वर द्रष्टुमिच्छामि ते रूपमैश्वरं पुरुषोत्तमं मन्यसे यदि तच्छक्यं मया द्रष्टुमिति प्रभो योगेश्वर ततो मे त्वं दर्शयात्मानमव्ययम् श्रीभगवानुवाच पश्यमि पार्थरूपाणि शतशोऽथसहस्रशः नानाविधानि दिव्यानि नानावर्णा कृतीनि च पश्चादित्यान् वसून् नृद्रा नश्विनौ मरुतस्तथा बहून्यदृष्टपूर्वाणि पश्यास्तर्याणि भारत इहैकस्थञ्जगत् कृत्स्नं पश्चाद्य सचराचरम् मम देहे गुडाकेशयच्चान्यद्रष्टुमिच्छसि न तु मां शक् यसे द्रष्टुं मनेनैव स्वचक्षुषा दिव्यं ददामिते तक्षु पश्यमे योगमैश्वरं संजय उवाच एवमुक्त्वा ततो राजन् महायोगीश्वरो हरि

गुलेपनम सर्वाश्चर्यम देवी सूर्य दिवसूर्यसहस्रस् भवेदुगपुत्थिता यदि भासदशी सा सियास महात्म जगत् थजगत्स् प्रभक्तमनेश्यवस्या शरीर पांडव सदा तत स विस्मृष्टो हृषनज प्रणम्य शिसा दीपंकृताजलिभाषत अर्जुन उवाच पशा देवादेव देहे सर्वास्तथा भूत ब्रह्मीशं कमला मृषिंश्च सर्वानुरगांश्च दिव्या अनीकबाहूदरवक्त्र नेत्रम् पश्यामि त्वां सर्वतोऽनन्तरूपम् स्नान्तमध्यन्न पुनस्तवादिम् पश्यामि विश्वेश्वर विश्वरूप किरीतिनङ्गदिनञ्चक्रीडञ्च तेजो राशिं सर्वतो दीतिमन्तम् पश्यामि त्वान्दुर्निरीक्षं समन्ताुतिमप्रमेयम् त्वमक्षरं परमौ त्वमस्य विश्वस्य परं निधानम् त्वमप्ययशाश्वतधर्मगोक्ता सनातनस्त्वं पुरुषो मतो मे अनादिमध्यान्तमनन्त वीर्यमनन्त पश्यामि

रुद्रादित्या वसभूये च साध्या विश्वेष्विनौ मरुतश्चोष्मपाश्च गन्धर्वयक्षा सुरसिद्धसङ्घा वीक्ष्यन्ते त्वां विस्मिताश्चैव सर्वे महत् ते बहुवक्त्र महाबाहो बहुबाहु रूपाद बहुतर बहुद्रंष्टाकल दृष्ट् लोका प्रव्यथिता नवस्पृशंदी तमने व्याता विशालनेत्रम् दृष्ट्वा हि त्वाम् प्रव्यथितान्तरात्मा धृतिन्न बिन्दामि समं च विष्णो करालानि च ते मुखानि

भीष्मो द्रोणसूतपुत्रस्तथासौ सः स्मदीयैरपि योधमुख्यैः वक्त्राणि ते त्वरमाणाभिशन्ति द्रंष्ट्राकरानि भयानकानि केचित् द्विलग्ना दशनान्तरेषु सन्दृश्यन्ते चूर्णितैरुत्तमाङ्गैः यथा नदीनां बहवो बुवेगास् समुद्रमेवा विमुखात्रवन्ति तथा तवामि नरलो कविरा विशंति वक्त्रान्य विविचालन्ति यथा प्रदीप तंजोलनं पतंगा विशंतिनाशा यसंब्रितविगा तथाइवनाशा यो विशंतिलोकास तवा विवक्त्रानि संब्रित

को भवानुग्ररूपो नमोऽस्तु ते देवपरप्रसीद विज्ञातुमिच्छामि भवन्तमाद्यं न हि प्रजानामि तपप्रवृत्तिम् श्रीभगवानुवाच कालोस्मिलोक क्षय कृत प्रवृद्धो लोकान् समाहर्तुमिह प्रवृत्तः ऋते पित्वा भविष्यन्ति सर्वे एव स्थिता प्रत्यनीकेषु योद्धाः तस्मात् त्वमुत्तिष्ठ यशो लभस्व जित् त्वा शत्रून भूं क्षराचम समृद्धं मयै वयतेनि हता पूर्वमेवा निमित्तमात्रं भवसัพ्य साचिन द्रोणञ्च भीष्मञ्च कर्णं तथा नपियो मया हतां स्तुञ्जहि माप्यतिष्ठा युद्धस्वजे ते त रक्षौसे भीतानि देशो सर्वे नमस्यन्ति च सिद्ध संघा कस्मात् च ते न नमि रन् महात्मन् ग्रियसे ब्रह्मणो

युर्यमोऽग्निर्वरुणः प्रजापतिस्त्वं प्रपितामहश्च नमो नमस्ते स्तु सहस्रकृत्वः पुनश्च भूयोऽपि नमो नमस्ते नमः पुरस्तादथ पृष्ठतस्ते नमोस्तु ते सर्वत एव सर्व अनंत वीर्यामित विक्रमस्त्वं सर्वं समाप्नोषि ततोऽसि सर्वः सखेति मत्वा प्रसभय हे कृष्ण हे यादव सखेति अजानता महिमानन्दवेदं मया प्रमादाप्रणयेन वापि यच्छा वः सार्थमसत्कृतोऽसि विहारशय्यासन भोजनेः एकोऽथ वा प्यच्युत तत् समक्षन् तत्क्षामयि त्वामहमप्रमेयम् पितासि लोकस्य चराचरस्य त्वमस्य पूज्यश्च गुरुर्गरीयान् न त्वत्समोऽस्त्यप्यधिकः कुतोन्यो लोकत्रयेप्यप्रतिमप् अदृष्टपूर्वम् ऋषितोऽस्मि दृष्ट्वा भयि न च प्रव्यथितम् मनोमि तदेवमी दर्शय देवरूपं प्रसीद देवेश जगन्निवास किरीटिनङ्गदिनञ्चक्रहस्तमिच्छामि त्वां द्रष्टुमहं तथैव तेनैव रूपेण चतुर्भुजेन सहस्रबाहो भवविष्व श्रीभगवानुवाच मया प्रसन्नेन न तवार्जुनेदं रूपं परं दर्शितमात्मयोगात् तेजोमयो विश्वमनन्तमातिं यन्मे त्वदन्येन न दृष्टपूर्वम् न वेदयज्ञाध्ययनैर्न दानैर्न च क्रियाभिर्नतपोभिरुक्रैः एवं रूपशक्य अहं नृलोके द्रष्टुं त्वदन्ये न कुरु प्रवीर मातेव्यथा मातविमूढभावो दृष्ट्वारूपरमित्रिङ्गमेदम् व्यपेतभिप्रीतमनाः पुनस्त्वं तदेवमीरूपमिदं प्रपश्य सञ्जय उवाच इत्यल्जुनौ वा सुदेवस्तथोक्त्वा स्वकं रूपं दर्शयामास भूय आश्वासयामा सच भीतमेन भूत्वा पुनः सौम्यवपुर्महात्मा अर्जुन उवाच दृष्ट्वे मतं मानुरं रूपं तव सौमिञ्जनादन इदानीमस्मि संवृत्तस्तचेताः प्रकृतिं गतः श्रीभगवानुवाच सुदुर्दर्शमिदं रूपं दृष्टवानसि यन्म देवाप्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः नाहौ वेदैर्न तपसा न दानिन न चेजया शक्य बहुविधो द्रष्टुन दृष्टवान सिमायथा भक्तिया तो शक्य अहमे बहुविधोर्जुन ज्ञातुंच तत्व प्रवेशुंच पर मत कर्म मत परमो मत भक्त निर्वैरः सर्वभूतेषु यः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सुब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे विश्वरूपदर्शनयो नाम नात्म एकादशोऽध्यायः ॐ श्रीकृष्णार्पणमस्तु योगेशं सच्चिदानन्दौ वासुदेवौ व्रजप्रियं धर्मसंस्थापकौ वीरं कृष्णौ वन्दे जगद्गुरुं कृष्णौ वन्दे जगद्गुरुं जय श्रीकृष्ण श्री गुरु चरण सरोज रज निज मनु मुकुर सुधारि बरनउँ रघुबर बिमल जसु जो दायक फल चारि बुद्धिहीन तनु जानिके सुमिरौं पवन कुमार बल बुद्धि विद्या देहु मोहि हरहु कले सबिकार जय हनुमान ज्ञान सागर जय कपि सती मुलोपौजागर रामदूत अतुलित बलधामा अंजनी पुत्र पवन सुतनामा महावीर विक्रम बजरंगी कुमति निवार सुमति के संगी कंचन परन विराज सुबेसा कानन कुंडल केसा हाथ वज्र ध्वजा ध्व कांधे मूज जने साजे शंकर सुवन केसरी नंदन तेज प्रताप महाजगवन्दन विद्या पुनति चार प्रभु चरित्र सुनिवेको लखन सीता मन बसिया सूक्ष्म रूप धरी चिं दिखावा बिकट रूप धरि लंक जरावा धरि असुर संहारे राम चंद्र के काज लाय लखन जियाए श्री रघुबीर हर शिवर लाए रघुपति की नी बहुत बड़ाई तुम मम प्रिय भरत सम भाई सहस बदन तुम रोजस गावे श्रीपति लगावे सनकादिक ब्रह्मा मुनी सा नारद साध सहित अहिसा जम कुबेर दिख पाल जहाँ ते कवि को विद कैसक कहाँते तुम उपकार सुग्री बहिकी नारम मिलाय दीना तुम्हारो मंत्र विभीषण माना लंकेश्वर है सब जग जाना जुग सहस्र जु... अचरज नाही दुर्गम काज जगत के देते सुगम अनुग्रह तुम्हारे दे राम दुआरे दुआ तुम्हारे वो तन आज्ञा बिनु पैसा सब सुख ला है तुम्हारी सरना तुम छक काहू को डरना पन तेज संभारो आप तीनों लोक हाथ हाकते कांपे भूत पिशाच निकट नहीं आवे महा जब हनुमत संकट ते हनुमान छुड़ावे जो तपस्वी राजा दिन के काज सकल तुम साजा और मनोरथ जो कोई लावे सोय जीवन फल पावे चारों जुग पर ताप तुम्हारा है पर जियारा साधु संत के तुम रखबारे असुर निकंदन राम दुला अष्ट सिद्धि नौ के नी माता राम रसायन तुम्हारे पासा सदार हो रघुपति के दासा तुम्हारे भजन राम को आवे जनम जनम के सुख विसरावे अंत काल रघु पर पुर जाय जनम हरि भक्त कहाई बता से सर्व सुख करई संकट कटे ते सब पीरा जो बिरे हनुमत बलबीरा जय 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 हनुमान गोसाई कृपा करो छूटी बंदी महासुख होई जो ये हनुमान चढ़ी हो